अथ षष्ठोऽध्यायः। कुमार ऊचुः अथ ते सम्प्रवक्ष्यामः सप्ताहश्रवणे विधिं सहायैर्वसुभिः सैव प्रायः साध्यो विधिः स्मृतः। दैवज्ञं तु समाहूय मुहूर्तं प्रेक्ष्य यत्नतः विवाहे यादृशं वित्तं तादृशं परिकल्पयेत्। नभस्य आश्विनोर्द्वौ च मार्गशीर्षः शुचिर्नभः एते मासः कथारम्भे श्रोत्रीणां मोक्षसूचकाः। मासानां विप्रहेयानि तानि त्याज्यानि सर्वथा सहायाश्चेत्तरे तत्र कर्तव्यासोद्यमास्ये। देशे देशे तथा सेयं वार्ता प्रेष्या प्रयत्नतः भविष्यति कथा चात्र आगन्तव्यं कुटुम्बिभिः। दूरे हरिकथा केचित् दूरे चाच्युतकीर्तनाः स्त्रियः शूद्रादयो ये च तेषां बोधो यतो भवेत्। देशे देशे विरक्ता ये वैष्णवाः कीर्तनोत्सुकाः तेष्वेव पत्रं प्रेष्यं च तल्लेखनमितीरितं। सतां समाजो भविता सप्तरात्रं सुदुर्लभः अपूर्वरसरूपैव कथा चात्र भविष्यति। श्रीभागवतपेयोस पानाय रसलम्पटाः भवन्तश्च तथा शीघ्र मायातः प्रेम तत्पराः। नावकाशः कदाचिच्चेत् दिनमात्रं तथापितो सर्वथा गमनं कार्यं क्षणोत्रैव सुदुर्लभः। एवमाकरणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत्। तीर्थे वापि वने वापि गृहे वा श्रवणं मतं विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलं। शोधनं मार्जनं भूमेर्लेपनं धातुमण्डनं गृहोपस्करमुद्धृत्य गृहकोणे निवेशयेत्। अरवाक्पञ्चाहतो यत्नास् दास्तीर्णानि प्रमेलयेत्। कर्तव्यो मण्डपः प्रोच्चैः कदलीखण्डमण्डितः फलपुष्पदलैर्विश्वक्वितानेन विराजितः। चतुर्दिक्षु ध्वजारोपो बहो सम्पद्विराजितः। ऊर्ध्वं सप्तैव लोकाश्च कल्पनीयः सविस्तरं तेषु विप्रा विरक्ताश्च स्थापनीयः प्रबोध्य च। पूर्वं तेषामासनानि कर्तव्यानि यथोत्तरं वक्तुश्चापि तदा दिव्य मासनं परिकल्पयेत्। उदङ्मुखो भवेद् वक्ता श्रोता वै प्राङ्मुखस्तदा प्राङ्मुखश्चेत् भवेद् वक्ता श्रोता चोदङ्मुखस्तदा। अथवा पूर्वदिज्ञेया पूज्यपूजकमध्यतः श्रोत्रीणामागमे प्रोक्ता देशकालादिको विदैः। विरक्तो वैष्णवो विप्रो वेदशास्त्रविशुद्धिकृत् दृष्टान्तकुशलो धीरो वक्ता कार्योऽति निःस्पृहः। अनेकधर्मविभ्रान्ताः स्थैराः पाखण्डवादिनः सुखशास्त्रकथोच्चारे त्याज्यास्ते यदि पण्डिताः। वक्तुः पार्श्वे सहायार्थम् अन्यः स्थाप्यस्तथाविधः। पण्डितः संशयच्छेत लोकबोधनतत्परः। वक्त्रा चौरं प्रकर्तव्यं दिनादरवाक्प्रवाप्तये। अरुणोदये सौनिवर्त्य शौचं स्नानं समाचरेत्। नित्यं संक्षेपतः कृत्वा सन्ध्याद्यं स्वं प्रयत्नतः। कथा विघ्नविघाताय गणनाथं प्रपूजयेत्। पितॄन् सन्तर्प्य शुद्ध्यर्थं प्रायश्चित्तं समाचरेत्।
मण्डलं च प्रकर्तव्यं तत्र स्थाप्यो हरिस्तथा कृष्णमुद्दिश्य मन्त्रेण चरित्पूजा विधिं क्रमात् प्रदक्षिणा नमस्कारान् पूजान्ते स्तुतिमाचरेत् संसारसागरे मग्नं दीनं मां करुणानिधे कर्ममोहगृहीताङ्गं मामुद्धर भवार्णवात् श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीपसमन्विता ततस्तु श्रीफलं धृत्वा नमस्कारं समाचरेत् स्तुतिः प्रसन्नचित्तेन कर्तव्या केवलं तदा श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव एवं दीनवचः प्रोच्य वक्तारं चाथ पूजयेत् सम्भूष्य वस्त्रभूषाभिः भोजान्ते तं च संस्तवेत् सुखरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत् कथाप्रकाशेन मदज्ञानं विनाशय तदग्रे नियमः पश्चात् कर्तव्यः श्रेयसे मुदा सप्तरात्रं यथाशक्त्या धारणीयः स एव हि वर्णं पञ्चविप्राणां कथाभङ्गनिवृत्तये कर्तव्यं तैर्हरे चाप्यं द्वादशाक्षरविद्यया ब्राह्मणान् वैष्णवांस्तान्यांस् तथा कीर्तनकारिणः नत्वा सम्पूज्य दत्ताज्ञः स्वयमासनमाविशेत् लोकवित्तधनागार पुत्रचिन्तां विदश्यत कथाचित्तः शुद्धमतिः स लभेत् फलमुत्तमम् आसूर्योदयमारभ्य सार्धत्रिप्रहरान्तकं वाचनीया कथा सम्यक् धीरकण्ठं सुधीमता कथाविरामः कर्तव्यो मध्याह्ने घटिकाद्वयं तत्कथामनुकार्यं वै कीर्तनं वैष्णवैस्तदा मलमूत्रजयार्थं हि लघ्वाहारः सुखावः हविष्यान्नेन कर्तव्यो एकवारं कथार्थिना उपोष्य सप्तरात्रं वै शक्तिश्चित् शृणुयात् तदा घृतपानं पयःपानं कृत्वा वै शृणुयात् सुखं फलाहारेण वा भाव्य मेकभुक्तेन वा पुनः सुखसाध्यं भवेद्यत्तु कर्तव्यं श्रवणाय तत् भोजनं तु वरं मन्ये कथाश्रवणकारकं नोपवासो वरः प्रोक्तः कथा विघ्नकरो यदि सप्ताहव्रतीनां पुंसां नियमान् शृणु नारद विष्णुदीक्षाविहीनानां नाधिकारः कथाश्रवे ब्रह्मचर्यमदः सुप्ति पत्रावल्यां तु भोजनं कथा समाप्तो भुक्तिं च कुर्यान्नित्यं कथाव्रती विदलं मधुतैलं च गरिष्ठान्नं तथैव च भावदुष्टं पर्युषितं जह्यान्नित्यं कथाव्रती कामं क्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषं दूरयेच्च कथाव्रती वेदवैष्णवविप्राणां गुरुगोव्रतीनां तथा स्त्रीराजमहतां निन्दां वर्जयेद्यः कथाव्रती रजस्वलान्त्यजाम्लेच्छ पतितव्रात्यकैस्तथा द्विजद्विवेदबाह्यश्च न वदेद्यः कथाव्रती सत्यं शौचं दयां मौन मार्जवं विनयं तथा उदारमानसं तद्वद् देवं कुर्यात् कथाव्रती दरिद्रश्च क्षयरोगी निर्भाग्यः पापकर्मवान् अनपत्यो मोक्षकामः शृणुयाच्च कथामिमां
अपुष्पाकाकवन्द्या च वन्द्याया च मृतार्भका स्रवद्गर्भा च या नारी तया श्राव्य प्रयत्नतः एतेषु विधिना श्रावे तदक्षयतरं भवेत् अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा एवं कृत्वा व्रतविधि मुद्यापनमथाचरेत् जन्माष्टमी व्रतमिव कर्तव्यं फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायो नोद्यापनाग्रह श्रवणेनैव भूतास्ते निष्कामा वैष्णवा यतः एवं नगाः यज्ञेऽस्मिन् सप्ताहे श्रोतृभिस्तदा पुस्तकस्य च वक्तुस्स पूजा कार्यातिभक्तितः प्रसाद तुलसीमाला श्रोतृभ्यस्ताथ दीयताम् मृदङ्गताल ललितं कर्तव्यं कीर्तनं ततः जय शब्दं नमः शब्दं शङ्ख शब्दं चकारयेत् विप्रेभ्यो याचकेभ्यश्च वित्तमन्नं च दीयताम् विरक्तश्चेत् भवेत् श्रोता गीतावाच्या परेहनि गृहस्थश्चेत् तदा होमः कर्तव्यः कर्मशान्तये प्रतिश्लोकं तु जुहुयात् विधिना दशमस्य च पायसं मधुसर्पिश्च एलान्नादिकसंयुतम् अथवा हवनं कुर्यात् गायत्र्या सुसमाहितः तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः होमासक्तो बुधो हौम्यं दद्यात् तत्फलसिद्धये नानाछिद्रनिरोधार्थं न्यूनताधिकतानयोः दोषयोः प्रशमार्थं च पठन्नाम सहस्रकं तेन सत्सफलं सर्वं नात्यस्मादधिकं यतः द्वादश ब्राह्मणान् पश्चात् भोजयन्मधुपायसैः दद्यात् सुवर्णं धेनुं च व्रतपूर्णत्वहेतवे सक्तौ फलत्रयमितं स्वर्णसिंहं विधाय च तत्रास्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरं सम्पूज्य वाहनाद्यैस्तदुपचारैः सदक्षिणं वस्त्रभूषणगन्धाद्यैः पूजिताय यतात्मने आचार्याय सुधीर्दत्त्वा मुक्तः स्यात् भवबन्धनैः एवं कृते विधाने च सर्वपापनिवारणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभम् धर्म कामार्थमोक्षाणां साधनं स्यान्न संशयः कुमाराऊचो इति ते कथितं सर्वं किं भूयः श्रोतुमिच्छसि श्रीमद्भागवतेनैव भुक्तिमुक्तिकरे स्थिते सूत उवाच इत्युक्त्वा ते महात्मानः प्रोचुरभागवतीं कथां सर्वपापहरां पुण्यां भुक्तिमुक्तिप्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियतात्मनां यथा विधि ततो देवं तुष्टुवो पुरुषोत्तमम् तदन्ते ज्ञानवैराग्य भक्तीनां पुष्टता परा तारुण्यं परमं चाभूत् सर्वभूतमनोहरम् नारदश्च कृतार्थोऽभूत् सिद्धे स्वीये मनोरथे पुलकीकृतसर्वाङ्गः परमानन्दसंभृतः एवं कथां समाकर्ण्य नारदो भगवत्प्रियः प्रेम गदगदया वाचा तानुवाच कृताञ्जलिः नारद उवाच धन्योऽस्म्यनुगृहीतोऽस्मि भवद्भिः करुणापरैः अद्य मे भगवान् लब्धः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यो वरं मन्ये तपोधनाः वैकुण्ठस्थो यतः कृष्णः श्रवणाद्यस्य लभ्यते सूत उवाच एवं ब्रुवति वै तत्र
नारदे वैष्णवोत्तमे परिभ्रमन् समायातः शुको योगेश्वरस्तदा तत्राययौ षोडशवार्षिकस्तदा व्यासात्मजो ज्ञानमहाब्धिचन्द्रमा कथावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सदस्य परमरुतेजसम् सद्यः समुत्थाय ददुर्महासनम् प्रीत्या सुरार्षिस्तमपूजयत् सुखम् स्थितो वदत् संशृणुतामलां गिरम् श्रीशुक उवाच निगमकल्पतरोर्गलितं फलम् सुखमुखादमृतद्रवसंयुतम् पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमात्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरोध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तज्जनात् श्रीमद्भागवतं पुराणतिलकं यद्वैष्णवानां धनं यस्मिन् परमहंसमेवममलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तत् शृण्वन् प्रपठन् विचारणपरो भक्त्या विमोचेन्नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययं रसः अतः पिबन्तु सदभाग्या मामुञ्चत कर्हि चेत् सूत उवाच एवं ब्रुवाणे सति बादरायणौ मध्ये सभायां हरिराविरासीत् प्रह्लादवल्योद्धव फाल्गुनादिभिर्प्रीतः सुरार्षिस्तमपूजयत् तान् दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रिरे कीर्तनमाग्रतस्तदा भवो भवान्या कमलासनास्तु तत्रागमत् कीर्तनदर्शनाय प्रह्लादस्थलधारी तरलगतितया सोद्धवः कांक्षधारी वीणाधारी सुरर्षिः स्वरकुशलतया रागकर्तार्जुनोऽभूत् इन्द्रो वादीन् मृदङ्गं जय जय सुकराः कीर्तने ते कुमारा यत्राग्रे भाववक्ता सरसरचनया व्यासपुत्रो बभूव नानार्थमध्ये त्रिकमेव तत्र भक्त्यादिकानां नटवत्सु तेजसाम् अलौकिकं कीर्तनमेतदीक्ष हरिः प्रसन्नोऽपि वचो ब्रवीत्
मत्तो वरं भावव्रेतात् वृणोध्वं प्रीतः कथा कीर्तनतोऽस्मि साम्प्रतम् श्रुत्वेति तद्वाक्यमते प्रसन्नाः प्रेमार्द्रचित्ता हरिमुचिरे ते नगाः गाथासु च सर्वभक्तैः एभिः स्वया भाव्यमिति प्रयत्नान् मनोरथोऽयं परिपूरणीयास्तथेति चोक्त्वान्तरधीयताच्युतः ततो नमस्तच्चरणेषु नारदः तथा सुखादेन पितापसांश्च अथ प्रहृष्टः परिनष्टमोहाः सर्वे ययोपीतकथामृतास्ते भक्तिः सुताभ्यां सह रक्षिता सा सहस्रे स्वकीयेऽपि तदा सुखेन अतो हरिर्भागवतस्य सेवनात् चित्तं समायाति वैष्णवानां दारिद्र्यदुःखज्वरदाहितानां मायापिशाचे परिमार्दितानां संसारसिन्धौ परिपातितानां क्षेमाय वै भागवतं प्रगर्जति। शौनक उवाच सुखेनोक्तं कदा राज्ञे गोकर्णेन कदा पुनः सुरसै कदा ब्राह्मैः छिन्दी मे संशयं त्विमं। सूत उवाच आकृष्णनिर्गमात्रिंशत् वर्षाधिकगते कलौ नवमीतो नभस्ये च कथारम्भं सुखोऽकरोत् परीक्षितश्रवणान्ते च कलौ वर्षशतद्वये शुद्धे शुचौ नवम्यां च धेनुजो कथयत् कथाम् तस्मादपि कलौ प्राप्ते 30 वर्षगते सति उचुरुर्जेशिते पक्षे नवम्यां ब्रह्मणः सुताः इत्येतत्ते समाख्यातं यत्पृष्टोऽहं त्वया नघ कलौ भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्ते हेतुमिह भक्तिविलासकारी सन्तः कथानकमिदं पिबतादरेण लोके हि तीर्थपरिशीलनसेवया किं स्वपुरुषमपि वीक्षपसहस्तं वदति यमः किल तस्य कर्णमूले परिहर भगवत् कथासु मत्तान् प्रभुरहमन्यनृणां न वैष्णवानाम् असारे संसारे विषया विषसङ्गाकुलधियः क्षणार्धं क्षेमार्थं पिबत सुखगाथा तुलसुधां किमर्थं व्यर्थं भो व्रजत कुपथे कुत्सितकथे परीक्षित साक्षियात् श्रवणगतमुक्त्युक्तिकथने रसप्रवाह संस्थेन श्रीशुके निरिता कथा
कंठे संबध्यते न स वैकुंठ प्रभुर्भवेत् इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सपदि निगदितं ते सहस्रपुञ्जं विलोक्य जगति सुखकथातो निर्मलं नास्ति किञ्चित् पिब परसुखहेतो द्वादशस्कन्धसारम् एतां यो नियततया शृणोति भक्त्या यस्तैनां कथयति शुद्धवैष्णवाग्रे तौ सम्यक् विधिकरणात् फलं लभेते यथार्थं न हि भुवने किमप्यसाध्यम् एतां यो नियततया शृणोति भक्त्या यस्तैनां कथयति शुद्धवैष्णवाग्रे तौ सम्यक् विधिकरणात् फलं लभेते यथार्थं न हि भुवने किमप्यसाध्यम्। जय जयति श्री पद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये श्रवण विधि कथनं नाम षष्ठोऽध्यायः समाप्तमिदं श्रीमद्भागवत महात्म्यं। हरि ओम तत्सत्। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे श्याम नारायण हे मुकुंद लक्ष्मीपते केशव वासुदेव। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। हे नाथ नारायण वासुदेव। हे लक्ष्मी नारायण वासुदेव। हे लक्ष्मी नारायण वासुदेव।